कदाचिदूचे पथवृत्तये रमां न सखा निवेश्यते इति ऋतिं प्रियाक्षुधार्तया जुगत् सुमानोऽपि दने मदावहे तदा त्वदालोकनकौतुकाद्ययौ वहान् पठान्ते पृथुकानुसायिनम् गतोऽयमाचर्यमयीं भवत्पुरीम् गृहेषु भवनं समेयवान् प्रविश्य वैकुण्ठमिवापनिर्वृतिं तवातिसम्भवं यातु किं पुनःजितं तं प्रियया च विजितं करे गृहीत्वा कथय पुरा कृतं गुरुदार गुरुधारचोदितैः अपर्तु वर्षं तजुषोस्मात् प्रदुकं बालादरा प्रगृह्यमुष्टौ सकृदाश्रिते त्वया कृतं कृतं नन्म्यतेति संभ्रमा अमा किलोपेत्यकरं रुरोदते भक्तेषु भक्तेन समानयित्वा स्वया भुरिं वसन्ने कनिशं महासुखं बता परेद्युर्धविणं निनाययौ विचेत्ररूपस्तव <Sit> यदि ह्वयाचिष्युतो वदामि ते व्रजन्नसौ वदक्तिलैलास्मि तमगति पुनः क्रमादपश्यन्मनधिप्रमालयं किं मार्गविभ्रंश इति भ्रमं क्षणम् प्रभो हम प्रविष्टस सददर्शवल्लभां सखी परितां मणिहेमभूषितां बोबोदचत महाद्भुताम् महाद्भुतां सरत्नशालासु वसन्नपि स्वयं समुन्नमत् भक्तिवरोमृतं ययौ त्वमेव मपूरित भक्तवाञ्चितो నారాయణ నారాయణ గోవింద్రీమానారాయణ నారాయణ గోవింద నారాయణ గోవింద లక్ష్మి నారాయణ నారాయణ గోవింద ఎనభై ఎనిమిదవ దశకమో అర్జునుడి గర్వ భంగము ప్రేవార్యపుత్ర काङ्क्षन्त्या मातुरुक्त्वा सुतलभितुशापाधिरन्या हितकसिपु भवान् शौरिजान् कंस भग्नान् अनीयैनान् प्रदर्श्य स्वपदमनयथा पूर्वपुत्रान् मरीचे बहुलाश्वं नृपतिं च भक्तिपूर्णम् युगपत्त्वमनुग्रहीतु कामो मिथिलां प्रापितः गच्छन् विमूर्तिरुभयोर्युगपन्निकेतम् एतेन भूरिविभवैर्विहितोपचारः अन्येन तद्दिनभृतैश्च फलोदनाद्यैः तुल्यं प्रसेदि च द भूयोधद्वारवत्यां द्विजतनयुक्तिं तत्प्रलापानपि त्वं को वा दैवं निरुन्धा इति किल कथयन् विश्ववोढाप्यसोढा ज्योष्ठोर्गर्वं विनेतुं त्वयि मनुजधिया कुण्ठितां चास्य बुद्धिं तत्वारूढां विधातुं परमतमपदप्रेक्षणेनेति मन्ये स्पष्टो जातो जनानाम् अध तदवसरे द्वारकामापपादः मैत्र्या तत्रोषितोऽसौ नवमसुतमत्रौ विप्रवर्यप्ररोदं श्रुत्वा चक्रे प्रतिज्ञामनुपहृत सुतसन्निवेक्षे कृशानं मानी त्वामपृष्ट्वा द्विजनिलयगतो बाणजालैर्महास्त्रैः वृन्दानः सूतिगेहं पुनरपि सहसा दृष्टनष्टे कुमारे याम्यै मैन्द्रीं तधान्यै सुरवरनगरे विदया साध्य सद्यो मोघोद्योगपतिष्यन् हुतभुजे भवता सस्मितं वारितोऽभूत् लोका व्यतीतस्तिमिरभयमधो